अथ श्रीगणेशमङ्गलाष्टकम्। गजाननाय गाङ्गेय सहजाय सरदात्मने गौरीप्रियतनुजाय गणेशयास्तु मङ्गलं। नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। इभवक्त्राय चन्द्रादिवन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टादायास्तु मङ्गलम्। सुमुखाय सुषुण्डाग्रो क्षिप्तामृतघटाय च सुखरीन्दनिवेव्याय सुखदायास्तु मङ्गलम्। चतुर्भुजाय चन्द्राय विलसन्मस्तकाय च चरणावनतानन्ततारणायास्तु मङ्गलम्। वक्रतुण्डाय वटवे बन्धाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्। प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनाथाय मङ्गलं हरसूनवे मङ्गलं विघ्नराजाय विघ्नहर्त्रेऽस्तु मङ्गलम्। श्लोकाष्टकमि पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। इति श्रीगणपतिमङ्गलाष्टकं सम्पूर्णम्। अथ श्रीगणेशमङ्गलाष्टकम्। गजाननाय गाङ्गेय सहजाय सरदात्मने गौरीप्रियतनुजाय गणेशयास्तु मङ्गलं। नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। इभवक्त्राय चन्द्रादिवन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टादायास्तु मङ्गलम्। सुमुखाय सुषुण्डाग्रो क्षिप्तामृतघटाय च सुखरीन्दनिवेव्याय सुखदायास्तु मङ्गलम्। चतुर्भुजाय चन्द्राय विलसन्मस्तकाय च चरणावनतानन्ततारणायास्तु मङ्गलम्। वक्रतुण्डाय वटवे बन्धाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्। प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनाथाय मङ्गलं हरसूनवे मङ्गलं विघ्नराजाय विघ्नहर्त्रेऽस्तु मङ्गलम्। श्लोकाष्टकमि पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। इति श्रीगणपतिमङ्गलाष्टकं सम्पूर्णम्। अथ श्रीगणेशमङ्गलाष्टकम्। गजाननाय गाङ्गेय सहजाय सरदात्मने गौरीप्रियतनुजाय गणेशयास्तु मङ्गलं। नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम्। इभवक्त्राय चन्द्रादिवन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टादायास्तु मङ्गलम्। सुमुखाय सुषुण्डाग्रो क्षिप्तामृतघटाय च सुखरीन्दनिवेव्याय सुखदायास्तु मङ्गलम्। चतुर्भुजाय चन्द्राय विलसन्मस्तकाय च चरणावनतानन्ततारणायास्तु मङ्गलम्। वक्रतुण्डाय वटवे बन्धाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम्। प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम्। मङ्गलं गणनाथाय मङ्गलं हरसूनवे मङ्गलं विघ्नराजाय विघ्नहर्त्रेऽस्तु मङ्गलम्। श्लोकाष्टकमि पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये। इति श्रीगणपतिमङ्गलाष्टकं सम्पूर्णम्। अथ श्रीगणेशमङ्गलाष्टकम्।
गजाननाय गाङ्गेय सहजाय सरदात्मने गौरीप्रियतनुजाय गणेशयास्तु मङ्गलं नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम् इभवक्त्राय चन्द्रादिवन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टादायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्रो क्षिप्तामृतघटाय च सुखरीन्दनिवेव्याय सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्राय विलसन्मस्तकाय च चरणावनतानन्ततारणायास्तु मङ्गलम् वक्रतुण्डाय वटवे बन्धाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनाथाय मङ्गलं हरसूनवे मङ्गलं विघ्नराजाय विघ्नहत्रेस्तु मङ्गलम् श्लोकाष्टकमि पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये इति श्रीगणपतिमङ्गलाष्टकं सम्पूर्णम्। अथ श्रीगणेशमङ्गलाष्टकम्। गजाननाय गाङ्गेय सहजाय सरदात्मने गौरीप्रियतनुजाय गणेशयास्तु मङ्गलं नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम् इभवक्त्राय चन्द्रादिवन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टादायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्रो क्षिप्तामृतघटाय च सुखरीन्दनिवेव्याय सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्राय विलसन्मस्तकाय च चरणावनतानन्ततारणायास्तु मङ्गलम् वक्रतुण्डाय वटवे बन्धाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनाथाय मङ्गलं हरसूनवे मङ्गलं विघ्नराजाय विघ्नहत्रेस्तु मङ्गलम् श्लोकाष्टकमि पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये इति श्रीगणपतिमङ्गलाष्टकं सम्पूर्णम्। अथ श्रीगणेशमङ्गलाष्टकम्। गजाननाय गाङ्गेय सहजाय सरदात्मने गौरीप्रियतनुजाय गणेशयास्तु मङ्गलं नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम् इभवक्त्राय चन्द्रादिवन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टादायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्रो क्षिप्तामृतघटाय च सुखरीन्दनिवेव्याय सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्राय विलसन्मस्तकाय च चरणावनतानन्ततारणायास्तु मङ्गलम् वक्रतुण्डाय वटवे बन्धाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनाथाय मङ्गलं हरसूनवे मङ्गलं विघ्नराजाय विघ्नहत्रेस्तु मङ्गलम् श्लोकाष्टकमि पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये इति श्रीगणपतिमङ्गलाष्टकं सम्पूर्णम्। अथ श्रीगणेशमङ्गलाष्टकम्।
गजाननाय गाङ्गेय सहजाय सरदात्मने गौरीप्रियतनुजाय गणेशयास्तु मङ्गलं नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम् इभवक्त्राय चन्द्रादिवन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टादायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्रो क्षिप्तामृतघटाय च सुखरीन्दनिवेव्याय सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्राय विलसन्मस्तकाय च चरणावनतानन्ततारणायास्तु मङ्गलम् वक्रतुण्डाय वटवे बन्धाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनाथाय मङ्गलं हरसूनवे मङ्गलं विघ्नराजाय विघ्नहत्रेस्तु मङ्गलम् श्लोकाष्टकमि पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये इति श्रीगणपतिमङ्गलाष्टकं सम्पूर्णम्। अथ श्रीगणेशमङ्गलाष्टकम्। गजाननाय गाङ्गेय सहजाय सरदात्मने गौरीप्रियतनुजाय गणेशयास्तु मङ्गलं नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम् इभवक्त्राय चन्द्रादिवन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टादायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्रो क्षिप्तामृतघटाय च सुखरीन्दनिवेव्याय सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्राय विलसन्मस्तकाय च चरणावनतानन्ततारणायास्तु मङ्गलम् वक्रतुण्डाय वटवे बन्धाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनाथाय मङ्गलं हरसूनवे मङ्गलं विघ्नराजाय विघ्नहत्रेस्तु मङ्गलम् श्लोकाष्टकमि पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये इति श्रीगणपतिमङ्गलाष्टकं सम्पूर्णम्। अथ श्रीगणेशमङ्गलाष्टकम्। गजाननाय गाङ्गेय सहजाय सरदात्मने गौरीप्रियतनुजाय गणेशयास्तु मङ्गलं नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम् इभवक्त्राय चन्द्रादिवन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टादायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्रो क्षिप्तामृतघटाय च सुखरीन्दनिवेव्याय सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्राय विलसन्मस्तकाय च चरणावनतानन्ततारणायास्तु मङ्गलम् वक्रतुण्डाय वटवे बन्धाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलम् मङ्गलं गणनाथाय मङ्गलं हरसूनवे मङ्गलं विघ्नराजाय विघ्नहत्रेस्तु मङ्गलम् श्लोकाष्टकमि पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये इति श्रीगणपतिमङ्गलाष्टकं सम्पूर्णम्। अथ श्रीगणेशमङ्गलाष्टकम्।
गजाननाय गाङ्गेय सहजाय सरदात्मने गौरीप्रियतनुजाय गणेशयास्तु मङ्गलं नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम् इभवक्त्राय चन्द्रादिवन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टादायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्रो क्षिप्तामृतघटाय च सुखरीन्दनिवेव्याय सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्राय विलसन्मस्तकाय च चरणावनतानन्ततारणायास्तु मङ्गलम् वक्रतुण्डाय वटवे बन्धाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलं प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलं मङ्गलं गणनाथाय मङ्गलं हरसूनवे मङ्गलं विघ्नराजाय विघ्नहर्त्रेऽस्तु मङ्गलम् श्लोकाष्टकमि पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये इति श्रीगणपतिमङ्गलाष्टकं सम्पूर्णम्। अथ श्रीगणेशमङ्गलाष्टकम्। गजाननाय गाङ्गेय सहजाय सरदात्मने गौरीप्रियतनुजाय गणेशयास्तु मङ्गलं नागयज्ञोपवीताय नतविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम् इभवक्त्राय चन्द्रादिवन्दिताय चिदात्मने ईशानप्रेमपात्राय चेष्टादायास्तु मङ्गलम् सुमुखाय सुषुण्डाग्रो क्षिप्तामृतघटाय च सुखरीन्दनिवेव्याय सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्राय विलसन्मस्तकाय च चरणावनतानन्ततारणायास्तु मङ्गलम् वक्रतुण्डाय वटवे बन्धाय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलं प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलं मङ्गलं गणनाथाय मङ्गलं हरसूनवे मङ्गलं विघ्नराजाय विघ्नहर्त्रेऽस्तु मङ्गलम् श्लोकाष्टकमि पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये इति श्रीगणपतिमङ्गलाष्टकं सम्पूर्णम्।